सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवेनादि भवे भवस्व भवोद्भवाय नमः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः फलविकरणाय नमो फलविकरणाय नमो बलाय नमो बलप्रवदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ